Rigveda Samhita, Indra and the conquest of Vritra. The focus shifts to Indra, the sovereign of strength who wields the Vajra to open the waters and restore vitality. He is praised as Vritrahan, the slayer of the serpent who enclosed the streams in darkness and caused the earth to grow still. With a thunderbolt forged by Twashtri, Indra broke this obstruction and released the rivers to flow freely once more. This represents a recurring cosmic act where the power of Indra shatters resistance and opens what was previously closed. He serves as a constant guarantor of cosmic function, establishing the space in which the sacred order can unfold. Indra is the dynamic principle within the cosmic order, ensuring that stagnation is prevented through heroic action. ಋಗ್ವೇದ ಸಂಹಿತ ವೀರರಾಜ ಇಂದ್ರದೇವನ ದಿವ್ಯ ವಿಜಯ. ಯಜ್ಞಾಗ್ನಿಯ ಶಾಂತಿಯಿಂದ ನಾವೀಗ ಮುನ್ನಡೆಯುತ್ತಿದ್ದೇವೆ. ಪ್ರಚಂಡ ಚಂಡ ಮಾರುತದ ಕಡೆಗೆ, ಪ್ರಖರ ಮಿಂಚಿನ ಕಡೆಗೆ, ಹಾಗೂ ಬಂಧನಕ್ಕೊಳಗಾಗಿದ್ದ ದೈವೀ ಶಕ್ತಿಯ ಸ್ಫೋಟಕ ಮುಕ್ತಿಯ ಕಡೆಗೆ. ಈ ಸೂಕ್ತಗಳು ದೇವತೆಗಳ ರಾಜನಾದ ಇಂದ್ರದೇವನವರ ಅಪ್ರತಿಮ ವಿಜಯವನ್ನು ವರ್ಣಿಸುತ್ತವೆ. ಇವರು ಅಜೇಯವಾದ ವಜ್ರಾಯುಧವನ್ನು ಧರಿಸಿದವರು, ವೃತ್ರಾಸುರನ ವಿನಾಶಕರು ಮತ್ತು ಆಕಾಶದ ಪವಿತ್ರ ಜಲರಾಶಿಗಳನ್ನು ಮುಕ್ತಗೊಳಿಸಿದ ದೇವತೆಗಳು. ಇಲ್ಲಿ ವೃತ್ರನು ಕೇವಲ ಪೌರಾಣಿಕ ರಾಕ್ಷಸನಲ್ಲ, ಅವನು ಜಡತ್ವ, ಬರಗಾಲ, ಅಜ್ಞಾನ ಮತ್ತು ನಿಶ್ಚಲತೆಯ ಸಂಕೇತ. ಇಂದ್ರದೇವನವರ ವಿಜಯವೆಂದರೆ ಅಜ್ಞಾನದ ಆವರಣವನ್ನು ಛೇದಿಸುವುದು, ಚೇತನದ ಚಲನೆಯನ್ನು ಪುನಃಸ್ಥಾಪಿಸುವುದು ಮತ್ತು ಜ್ಞಾನದ ಪ್ರವಾಹವನ್ನು ಮುಕ್ತಗೊಳಿಸುವುದು ಎಂದರ್ಥ. ಇದು ಋಗ್ವೇದದ ಸಾಹಸಮಯ ವಾಣಿ. ಇದು ಕೇವಲ ಯುದ್ಧದ ಭಾಷೆಯಲ್ಲ, ಬದಲಿಗೆ ಬ್ರಹ್ಮಾಂಡದ ಮೇಲೆ ಸಾಧಿಸಿದ ವಿಜಯದ ಭಾಷೆ. ಇಲ್ಲಿ ಚಲನೆಯು ನಿಶ್ಚಲತೆಯನ್ನು ಜಯಿಸುತ್ತದೆ, ಮಳೆಯು ಬರಗಾಲವನ್ನು ಅಂತ್ಯಗೊಳಿಸುತ್ತದೆ ಮತ್ತು ಸತ್ಯದ ಸ್ಪಷ್ಟತೆಯು ಅಜ್ಞಾನದ ಕತ್ತಲೆಯನ್ನು ಚೆದುರಿಸುತ್ತದೆ. ಆಕಾಶದ ಮಿಂಚು, ಮೇಘಗಳು ಮತ್ತು ಗಂಭೀರವಾದ ಗುಡುಗು ಇವೆಲ್ಲವೂ ಇಂದ್ರದೇವನವರ ಅದಮ್ಯ ಶಕ್ತಿಯನ್ನು ಪ್ರತಿನಿಧಿಸುತ್ತವೆ. ಇವರು ಕೇವಲ ದೂರದ ಲೋಕದ ದೇವತೆಯಲ್ಲ, ಇವರು ನಮ್ಮೊಳಗಿರುವ ವಿವೇಚನಾಶಕ್ತಿ ಮತ್ತು ನಮ್ಮ ಆಂತರಿಕ ಅಡೆತಡೆಗಳನ್ನು ಛೇದಿಸುವ ಅಚಲ ಸಾಮರ್ಥ್ಯ. ಈ ಪವಿತ್ರ ಸೂಕ್ತಗಳು ನಮಗೊಂದು ಸತ್ಯವನ್ನು ಬೋಧಿಸುತ್ತವೆ. ಲೋಕದಲ್ಲಿ ಮತ್ತು ಮಾನವನ ಅಂತರಾತ್ಮದಲ್ಲಿ ಸತ್ಯದ ಪರಿಚಲನೆಯನ್ನು ಪುನಃಸ್ಥಾಪಿಸುವುದೇ ಇಂದ್ರದೇವನವರ ಪರಮಕಾರ್ಯ. ನಮ್ಮೆಲ್ಲರ ಒಳಗಿರುವ ಆ ಇಂದ್ರಚೇತನವು ಜಾಗೃತವಾಗಲಿ. ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಏಕಾಯಾಮೋಪಗವ್ಯಂ ತೈಂದ್ರಮಸ್ಮಾಕಂ ಸುಪ್ರಮಾದಿಂ ವಾ ವೃಧಾತಿ ಅನಾವೃಣಃ ಕುವಿದಾತಸ್ಯ ರಾಯೋಗಭಾಂಗೆ ಸಂಪರಮಾವರ್ಜದೇನಃ ಉಪೇರಗಂ ಧನದಾಮಪ್ರತೀತಂ ಜುಷ್ಟಾಂ ನಸ್ಯೇನೋಪಸತಿಂ ಪದಾಮಿ ಇಂದ್ರಂ ನಮಸ್ಯನ್ನೋಪಮೇಭಿರರ್ಕೈರ್ಯಸ್ತೋತೃಭ್ಯೋ ಹವ್ಯೋ ಅಸ್ತಿ ಯಾಮನ್ನೆ ನಿಸರ್ವಸೇನಯುಷಧೀಂದ್ರಸತ್ತಸಮಯೋಗಾಜನಿಯಸ್ಯ ಪಷ್ಟಿ ಚೋಷ್ಕೂಯಮಾನ ಇಂದ್ರಭೂರಿ ವಾಮಂ ವಾಪಣಿರ್ಭೂರಸ್ಮದಧಿಭ್ರವೃದ್ಧ ವಧೀರ್ಹಿರಸ್ಯಂ ಧನಿನಂ ಗಣೇನಾನ್ಯೇಕಶ್ಚರನ್ನುಪಸಾಕೇಭೀರಿಂದ್ರ ಧನೋರಥಿ ವಿಷುಣಕ್ತೆ ವ್ಯಾಯನ್ನಯಜ್ವಾಲಸ್ತನಕಾಃ ಪ್ರೇತೀಮೇಯುಃ ಪರಾಗच्छीर्णावृजस्त इन्द्रायज्वानो यज्वाभिस्पर्धमानाः प्रयद्दिवो हरिवस्तादरुद्रनिरव्रताम् कथमो रोदस्योः अयो यत्सन्नणपद्यस्य सेनामयादयम् रक्षितयो नमग्वाः वृषायुधो न वज्रयो निरष्टाः प्रवद्भिरिन्द्राश्रितयम् दायन् प्रवेदान् रुदतो दक्षदश्चायोधयो रजस इन्द्रपारे अवादहो दिवाद
मुत्या प्रसन्वदस्तु वदः संसमावः चक्रानाथः परीणहम् पृथिव्या हिरण्येन मणिना शुम्भमानाः नयन्मानादस्तिरस्त इन्द्रम् परिस्पसो अदधात् सूर्येण पर्यनिन्द्ररोदसी उभे अभूभोजेर्महिना विश्वदस्सीम् अमन्यमानान् अभिमन्यमानेर्ब्रह्मवीरतमोदस्योमिन्द्र तदेकः पृथिव्या अन्तमापन्नमायाभिर्धनताम् पर्यभूवन् इदम् वज्रम् मृळभश्चक्र इन्द्रो निर्ज्योतिषातमसोगाधुक्षत् अनस्वदामक्षरन्नापो अस्यावर्धतमध्यानाव्यानाम् सद्धीनेन मनसादमिन्द्रवोजिष्ठेन हन्वनाहन्नभिद्यून् याविध्यति लेपितस्य दृढाविसङ्गिनामभिनच्छुष्णमिन्द्राः यावत्तरामघवन्यावतो यो वज्रेण शत्रोमवधीः प्रधन्यम् अभिषिद्मादिनादस्य तत्रोन्निरिग्नेन वृषभेनापुरोभेत् संवज्रेणादिरत्रमिन्द्रप्रस्वामधिवादिरच्छाददानः आवक्कुत्समिन्द्र यस्मिन् जागम् रावो युध्यन्तम् वृषभन्तसद्यम् सभच्यूतो रेणुर्नक्षदद्यामुच्छ्वैर्तेजो निराह्यायतस्थौ आवस्वमम् वृषभन्तुभ्या सुक्षेत्रजेषे मघवाञ्छित्रेमाम् यो किलत्रादस्तिवांसो अक्रन् शत्रो यदामधरामेदनाकः निश्चिन्ना अद्याभवतम् न वेदसा विभुर्भाव्याम उतरातिरश्विना युवोरियन्द्रम् हिम्ये भवासोऽभ्यायम् सेन्या भवतम् मनीषिभिः पवयो मधुवाहनेन ते सोमस्य वेनामघविस्वजिद्विदुः त्रयस्कम्भारस्य भिदात आरभेत्तिर्नक्तम् यातस्तिर्वस्विनादिवाः समाने अहङ्ग्रिरावत्यगोहनात्रिहत्ययज्ञम् मधूना विविक्षतम् निर्वाजापतीरिषो अश्विना इवम् दोषा अस्मभ्यमुषतश्च पिन्वतम् निर्वर्तिर्यादादर्णोपदेहने त्रिसुप्राप्ये त्रेधेव शिक्षतम् निर्नान्त्यम् वहदमस्विना इवम् दृक्पृक्षो अस्मे अक्षरे एव पिन्वतम् निर्नारयम् वहदमस्विना इवम् दृग्देवता त्रिहृदावदम् धियाः निःसौभगत्वम् त्रिहृतस्रवाम् दिनसृष्टम् वाम् सूरे दुहितारुहक्रतम् निर्ना अश्विना दिव्यानि भेषजादिभिः पार्थिवाभित्रिरुदत्तमध्यः ओमानम् संयात्मकाय सूरवे त्रिधातु शर्मवहदम् सुभस्पती निर्ना अश्विना यजता दिवे दिवे वरित्रिधातो पृथिवीमासायतम् तिस्रोणा सत्यारथ्यापरावत आत्मे भवादस्वसाराणि गच्छतम् त्रिरश्विना सिन्धुभिः सप्तमाद्रिभिस्त्रय आहावास्त्रेधाहविष्कृतम् तिस्रः पृथिवीरुपरिप्रपाधिवो नागम् रक्षेते द्विभिरत्यभिर्हिताम् वात्रीचक्रातिर्वृधोरथस्य क्वा अत्रयो बन्धुरो येतनीलाः कदा योगो वाजिनो रासभस्तयेन यज्ञम् नासत्योपजातः आनासत्यागच्छतम् भूयते हविर्मध्वः पिबतम् मधुपेभिरासभिः युवोर्हिपूर्वम् सवितोषसोरसमृताय चित्रम् घृतवन्तमिष्यति आनासत्या त्रिभिरेकादशैरिह देवेभिर्यातम् मधुपेजमस्विना राजस्तारिष्टम् नीरवाम् निरक्षतम् वेधतम् वेषो भवतम् स चाभुवा आनो अश्विना त्रिवृतारथेनार्वाञ्चम् प्रजम्बहतम् सुवीरम् शृण्वन्ता
गृहे च न भवतम् पायसादौ क्वयाम् प्रथमम् स्वस्तये क्वयामि मित्रावरुणा विहावसे क्वयामिरात्रीम् जगतो निवेशनीम् क्वयामि देवम् सवितारमूतये आकृष्णेन रजसा वर्तमानो निवेशयन् अमृतम् च हिरण्येन च विचारथेना देवो यानि भुवनानि पश्यन् याति देवः प्रपदायात्युद्भदायाति शुभ्राभ्याम् यजतो हरिभ्याम् आदेवो याति सविता परावतो भविष्वादुरिता बाधमानः अभिवेदम् कृतणेर्विश्वरूपम् हिरण्यसंयम् यजतो बृहन्तम् आस्थाक्रसम् सविता चित्रभानः कृष्णारदाम् शिलवीषीम् दधानः विजयाच्छावास्ति दिपादो अख्यन्रथम् हिरण्यप्रमुखम् वहन्तः शश्वद्विशस्य विदुर्दैव्यस्योपस्थे विस्ता भुवनानि वस्तुः विश्वाद्यावस्य विदुर्द्वा उपस्थान्येकायवस्य भुवने विराटाट् आनिन्दरथ्यमृताधीतस्तुरिह ब्रावीतुजहुतस्तिकेतत् विसुवर्णो अन्तरिक्षान्यख्यभीरवे वा असुरस्वनीतः वेदानीम् सूर्यः कस्तिकेतकथमाञ्जामस्तिरस्यादान अष्टौ व्याख्यककुभः पृथिव्या स्त्रीधन्वयोजना सप्तसिन्धून् हिरण्याक्षस्य पिता देवाघातरत्नादासु देवार्याणि हिरण्यवाणस्य पिता विचर्षणिरुभेद्या वा पृथिवी अन्तरीयते अपामी वाम् बाध देवेति सूर्यमभिकृष्णेन रजसाद्यावृणोति हिरण्यहस्तो असुरस्तु नीधस्तु प्रलीकस्तु वाङ्यात्पर्वान् अपसेधम् रक्षतो यातुधानानस्ता देवव्राजिदोषम् क्रीणानः ये देवन्धा सवितः पूर्व्यासो रेणवस्तु कृता अन्तरिक्षे तेभिर्नो अद्यपतिभिः सुखेभिर्चा च नो अधीच ब्रूहि देव प्रभो यत्त्वम् पूरोणाम् दिशाम् देवयतीनाम् अग्निम् सूक्तेभिर्वजोभिरीमहेयम् धीमिदन्यजीवते जगातो अग्निम् दधिरे सहो वृथम् अविष्मम् तो विधेमते सत्त्वम् नो अद्य सुमना जिहाविता भवावाजेषु सञ्ज्ञा तद्वादूतम् व्रीणीमहे होदारम् विश्ववेदम् पठस्ते सतो विचारम् यत्ययो दिविस्क्रीसन्दिभागवाः देवासस्तावरो नो मित्रोर्यमासम् दूतम् भ्रत्रविन्धते विश्वंसो अग्ने जयते त्वया धनम् यस्ते ददा समत्याः मन्द्रो होता गृहवाधिरग्ने दूतो विशामासि स्वे विश्वासङ्गादायम् व्रता ध्रुवाजानि देवा अगन्वदा स्वे लग्ने सुभगे यज्ञविसमाहूयते हविः सत्पर्णो अद्य सुमना उत परम् यक्षि देवान् सुवीर्या गम्भे मित्थानमस्ति नमुपस्वराजमासते होत्राभिरग्निम् मनोरस्तमिन्धते धर्माम् स्वाधिस्पृधाः घनन्तो वृत्रमातरन् रोदसी अपपुरुक्षयाय चक्रिरे भुवर्कन्वे वृषाद्युम्याहो नः क्रन्ददस्वोकविष्टिषु संसीदस्व महाशिशोचस्वदेव वीतमः विधो ममग्ने अरुणम् वीयेद्यसृजप्रशस्तदर्शनम् यन्त्वा देवा सोमनवेदधुरिहयजिष्टम् नव्यवाहन जगन्कन्भो मेध्यादिजर्धनस्पृतम् यम् मृगायमो वस्तुतः
यमग्निम् मेध्यादिभिः कन्वादीधरितादधि तस्य प्रेणोदीदियुस्तमिमानिजस्तमग्निम् वर्धयामसि राजस्वोर्धिस्वधावोऽस्ति हितेऽग्ने देवेष्वाप्यम् संवादस्य श्रुत्यस्य राजसितनो मृणमहासि ऊर्ध्वभूषणभूतये तिष्ठा देवो न सविता ऊर्ध्वो वाजस्य सनीताय धन्यभिर्वागद्भिर्विह्वयामहे ऊर्ध्वो नः पाक्यम् न सोनिकेतुना विश्वन्दमतृणम् वः ऊर्ध्वान् चरथाय जीवसे विदा देवेषु नोदुवाः पाहिनो अग्ने रक्षसः पाहि धूर्तेरराम्नः पाहि रीषदुतपादिघांसतो बृहद्भातो जविष्य घने भविष्मद्विजराम्नस्तपद्यम् भयो अस्मद्धृगन् यो मर्त्यश्चिशीते अत्यक्तभिर्मानस्त रिपुरीशत अग्निर्वौने सुवीर्यमग्निः कन्वाय सौभगम् अग्निः प्रावन् मित्रोदमेध्यादिमग्निः सातावोपस्तुतम् अग्निना सर्वसंयतम् परामत उग्रादेवम् हवामहे अग्निर्न यन्नववास्त्वम् बृहद्राथम् दुर्वीतिम् दस्य भेषः नित्वामग्ने मनुर्दधे ज्योतिर्जनायसस्वते ीते सकन्वाऋतजातवक्षितो यन्नामस्यन्ति दृष्टयाः पेषासो अग्नेरमावन्तो अर्चयो भीमासो नः प्रतीकये रक्षस्विनः सदविद्यातुमावतो विश्वम् तमतृणम् दः क्रीडम् वश्यर्धो मारुतमनर्वाणम् रथे शुभम् कण्वा अभिप्रगायत ये वृषादिभिर्वृष्टिभिः साकम् वासीभिरञ्जिभिः अजायन्तस्वभानवः येव गण्डयेषाम् कदाहस्तेषु यद्वदान् नियामम् चित्तमृञ्जते प्रवःसर्धाय कृष्णाये वेषद्यम् नाय कृष्णे देवत्तम् ब्रह्म गायत प्रसुरम् सागोश्रद्धम् प्रेरम् यच्छद्धो मारुतम् जम्भेन सस्यमावृधे ओ परिनिष्ठानो दिवश्चग्मश्च धूतयः यत्सीमन्तम् न धूनुष दिवोयामायमानोषो दध्रमुग्राय मन्यवे जिगीरपर्वतो गिरिः येषामग्नेषु पृथिवीजुर्वाङ्गीव विष्पतिः भियायामेषु रेजते स्थिरम् भियानामेषाम् वयो मातुर्निरेतवे यत्सेमनुद्विदासवाः उदृत्ये सोनभोगिरः काष्ठाग्नेष्वत्र भास्राभिज्ञातवे किञ्चिद्घादीर्घम् वृथम् विहोनपादमनद्धम् प्रत्यावयम् जियामाभिः मरुतो यद्धवो फलम् जनान्वजुच्चवीतन गिरीन्द्रजुच्चवीतन यद्धयान्ति मरुतस्तम् बभ्रुवते ध्वन्ना शृणोति कश्चिदेषाम् प्रजादशीभमाशुभिः सन्ति कन्वेषु बोधुवाः तत्रोषुमादयाध्यै अस्ति हिष्मामदाय भस्मजष्मामजमेषाम् विश्वम् जीवसे तद्धनूनम् गतः प्रियः पिता पुत्रम् न हस्तयोः दधित्वे वृत्तपरिहिणः नूनम् गत्वो अर्थम् गन्तादिवो न पृथिव्याः भोगावो नरण्यन्ति वस्तुम्नानव्याम् सुमरुदक्ष्मासुमिता ओ विश्वानि सौभगा यद्योजम् वृष्टिमातरो मत्ता सस्यादाना स्तोतावो अमृतस्यात् मावो मृगो नयवसे जरिका भूतजोष्यः
तथा यमस्य धातुप मोषणः परापरा निर्वेजर्दुर्भणावधीत् पदेष्टकृष्णाया सह सत्यम् तेषामवन्तो धन्वन्दिला रुद्रिया सह मिहम् गण्वन्त्यभाता वास्वेव विद्युन्मीवादिवत्सन्नमातासि भक्ति यदेषाम् वृष्टिरसर्जि दिवादित्तमः कृण्वन्ति वर्जन्येनोदभागेन यत्पृथिवीम् युञ्जन्ति अधस्तनान् मरुताम् विस्तमासत्तमार्थीवम् अरेजन्तः प्रमाणूढाः मरुतो वेणुपाणिभिः चित्रारोधस्वदीरनो यादेवहित्रयामभिः स्थिरावस्तन्तु मे मयोरथा अश्वासयेषाम् सुसंस्कृता अभीशवः अच्छावदातना गिराजराये ब्रह्मणस्पतिम् अग्न्यम् मित्रम् नदर्शनम् विमीः स्वागमास्ये पर्जन्य इव ततनः गायत्र मुख्यम् पन्दस्तमारूदम् घनम् जेषम् परस्युमर्कियम् अस्मे वृद्धासन्धिया प्रयजिच्छापरावतः सूर्यन्नवादवस्य कस्य कृत्वा मरुतः कस्य वर्पसाकम् यातकमभूतयः स्थिरावस्तम् वायुधापरानुने वीरो बुधप्रतिष्कभे युष्टागमस्तुतवीमणीयसीमामर्त्यस्य माजिनाः पराहयस्थिरम् हसनो वर्तयथा गुरु यादनवनियः पृथिव्याम् व्यासाः पर्वतानाम् न हि वः शत्रुर्विविदे अधिज्य विन भूम्याम् निदादतः कृष्णागमस्तुतवीशीतनायुजा रुद्रासो नोचिदाधृगे प्रमे वयम् दिपर्वतान् विविञ्जन्ति वनस्पतीन् प्रोआरदमरुतो धर्मदा इव देवासस्तर्वयाभिषा उपोरसेषु कृषदीनयुद्धम् वृष्टिर्वहति रोहीतः आभोजामाय पृथिवी चेदश्रोतवी भयम् तमानुषाः आवो मक्षूदनायकम् रुद्रावो वृणीमहे गन्तानूनम् नोपसायथा पुरेच्छागन्वाय विद्युषे युष्मेषितो मरुतोमर्त्येषितायो नो अभ्वजीषते विदम् योजसपसाव्योजसा वियुष्माकाभिरूतिभिः असामिनप्रायज्य वक्तन्वम् तदप्राजेतसः असामिभिर्मरुदानभूतिभिर्दन्ता वृष्टिम् न विद्युताः असाम् योजो विवृषासुदानवोसा विधूतयस्तवाः विषिद्विषे मरुतः परिमन्यबलिषम् न सृजदद्विषम् उत्तिष्ठ ब्रह्मणस्पते देवयन्तस्ते महे उपप्रयन्तु मरुतः सुदानभैन्द्रप्रासोर्भवासचा स्वामिद्धिसाषदस्पुत्रमत्यामुपब्रूते धने हिते सुवीर्यम् मरुताश्वस्यम् दधीतयो वासके त्रैतब्रह्मणस्पतिः प्रदेव्येतु सुहृता अच्छा वीरम् नर्यम् पङ्क्तिराधसम् देवायज्ञम् नयन्तु नः यो बाधते ददादिशो नरम् वसुदधत्ते अक्षीतिस्रवाः तस्मायिलाम् सुवीरामाय यामहे सुप्रतोत्तिमनेकसम् प्रणोनम् ब्रह्मणस्पतिर्मन्त्रम् वदत्युक्थ्यम् यस्मिन्निन्द्रो वरुणो मित्रो अर्यमा देवावोकांसि जगृहे तमिन्वो देवा विदधेषु सम्भुवम् मन्त्रम् देवा अनेहसम् इमाम् च वाचम् प्रतिहर्यथा नरो विश्वे द्वामावो अस्नवत् को देवयम् दमस्नवज्जनम् को वृत्तपरिहिषम् प्रप्रदास्वान्नृत्याभिरर्चितान् दर्वावक्षयम् दधे उपक्षत्रम् वृञ्जीदहन्ति राजभिर्भ
ऋषिम् दधे नास्य वर्तानतरुतो महाधनेनार्भे अस्ति वज्रिणाः यम् रक्षन्ति प्रचेदसो वरुणो मित्रो अर्यमा नो चित्सदभ्यते जनाः यम् बाहुदेव विप्रदिवान् निमर्त्यम् ऋषः अरिष्टः सर्वा येधते विदुर्गा विद्विषः पुरोघ्नन्ति राजानयेषाम् नयम् विदुरितादिरः सुखः पन्था अनक्षरादित्या सऋतम् यते नात्रावधादो अस्ति वः यम् यज्ञम् न यथा नरादित्या ऋजुनापथा प्रवस्तधीतयेन सत् सरत्रम् वर्त्यो वसु विश्वम् लोकमुदत्मना अच्छा गच्छत्यस्कृतः कथाधामसखायस्तोमम् मित्रस्यार्यम् नः मयित्सरो वरुणस्य मा भोघ्नन्तम् वासवन्तम् प्रतीवोचे भजन्तम् सुम्नैरिद्वा विवासे चतुरश्चिद्दमानाद्विधीयादानि धातोः न दूरुक्ताय स्पृहयेत् सम्पूषन्नध्वनस्तिरव्यम्भो विमुचो नपात् सक्ष्वादेव प्रणस्पुरः यो नः पूषन्नघोवृको दुःसेव आदिदेशति अपस्मृतम् वसो जाहि अपत्यम् परिबन्धिनम् षीवानम् हुरस्थितम् दूरमधिस्मृतेन च त्वन्तस्य द्वया विनोघसम् तस्य कस्यचित् पदाभितिष्ठतपूषिम् आदत्ते दस्रवन्तुमः पूषन्नवो वृणीमहे येन पितॄन् चोदयः अथा नो विश्वसौभगहिरण्यवासीमत्तम धनानि सुषणाकृधि अतीनस्ततो नयसुगानः सुपथा वृणो पूषन्निह कृतम् विदः अभिसूयपसन्नजननवज्वारो अध्वाने पूषन्निह कृतम् विदः शक्तिमूर्धिप्रयम् सिदधिः प्राश्युतरम् पूषन्निह कृतम् विदः न पूषणम् मेधामसि सूक्तैरभिरेणीमसि वसूनिरस्त्वमीमहे कद्रुद्राय प्रचेदसे मे हृष्टमायतव्यासे भोजे वसन्तमम् हृदे यथा नो अदितिः करत्पश्वेभ्यो यथा गवे यथा तोकाय रुद्रियम् यथा नो मित्रो वरुणो यथा रुद्रस्तिकेदति यथा विश्वे सजोषसः गाथवादिम् मेघवादिम् रुद्रम् जलाशभेषजम् तच्छय्यास्तु नमीमहे यः शुक्रजीव सूर्यो हिरण्यमिव रोचते श्रेष्ठो देवानाम् वसुः शर्णः करत्यर्वते सुखम् मेषाय मेष्ये वृद्धो नारिभ्यो गवे अस्मे सोमश्रियमधिनिते हि सदस्य नृणाम् महिश्रमस्तु विनृम्णम् मानस्वामपरिवाधो मारादयो जुहुनन्त आनयिन्दो वाजे भज यास्ते प्रजा अमृतस्य परस्मिन्धामन् मृतस्य मूर्धानाभा सोमवेन आभूषन्ति सोमवेदः अर्धे विवस्वजुरदश्चित्रम् राधो अमर्त्य आधाशुके याजवेदो महात्महत्या देवाम् पूर्णद्बुधाः जुष्टो हि दूतो असीहव्यमारणोऽग्ने रथीरध्वराणाम् सजोरश्विभ्यामुषसा सुवीर्यमस्ते श्रवो बृहत् अद्यादोतम् ऋणीमहे वसुर्भग्न्यम् पूर्वप्रियम् धूमकेतुम् भार्यजीवम् ज्योतिषयज्ञानामध्वरसृजम् श्रेष्ठम् जविष्ठमतीथिम् स्वाहुतम् दुष्टम् जनाय दासुषे देवाङ्गच्छायातवे जातवेदसमग्निमीषे
विष्टिषु समिष्यामि त्वामहम् विश्वस्यामृतभोजन अग्ने प्रादाराममृतम् वियेध्ययजिष्ठम् हव्यवाहन सुसंसो बोधिगणतेज विद्यमधूजित्वस्वाहुरः प्रस्कन्मस्य प्रतिरन्नायुद्धीवसे नमस्यादीव्यञ्जनम् होतारम् विश्ववेदसंसम् हेत्वा विष युन्धते सकालपुरुहोदप्रचेदसोऽग्ने देवाद्रवते सवितारमुषसामस्विना भगामग्निम् व्योक्तिषक्षपाः कन्वादस्ता सुतसो मासयुन्धते हव्यवाहम् स्वध्वर अतिर्षध्वराणामग्ने दूतो विशामसि उषर्बुधावरसोमावीतये देवा अद्य स्वधृताः अग्ने पूर्वानोषधो विभावसो भीतेषा विश्वदर्शनः असिक्रामेष्वपिता पुरोहितोऽसि यज्ञेषु मानूढः नित्वा यज्ञस्य साधारणमग्ने होतारमृत्युजम् मनुष्यद्देव धीमहि प्रचेदनम् धीरम् दूतममर्त्यम् तद्देवानाम् मित्रमः पुरोहितोऽन्तरोजासि दूत्यम् सिन्धोरिव प्रस्वानिदासभूर्मयोग्नेर्भ्राजन्ते अर्चनाः श्रुतिस्वत्कर्णवह्नेभिर्देवैरग्ने सजामभिः आसीदन्तु बर्हिषि मित्रो अर्यमाप्राधर्यावाणो अध्वरम् शृण्वन्तु स्तोमम् मरुतः सुदानवोऽग्निजक्पालितावृथाः पिबतु सोमम् मनो नो धृतव्रातोऽस्मिभ्यामुषसा सजूः त्वमग्नेवसोऽम् गृहरुद्राम् आदित्याम् उत यजाश्वध्वरम् जनम् मनोजातम् घृतपृषम् सृष्टिवानो जिदाशुरे देवा अग्ने विचेतसः तान् प्रोहितस्त्वनिर्वणस्त्रयस्त्रम् सतमावाह प्रियमेधपदत्रिवज्जातवेदो विरूपवत् अङ्गिरस्वन्महिव्रतप्तस्कन्वस्य श्रुधीहवम् मलीकेनमभूतये प्रियमेधाहूषता राजन्तमध्वराणामग्निम् शुक्रेण शोचिषा घृताहवनसञ्चेवाभुशुश्रुधीगिराः याभिः कण्वस्य सोनवोहवन्तेव शेत्वा वाम् चित्रस्रवस्तमहवन्ते विक्षुदन्तवाः सोजिष्ठेदम्बुरप्रजाते हव्यायवोढावे निर्वाहोदारवृत्तिजम् दधिरेव सुवित्तमम् श्रुतन्नम् सप्रशस्तमम् विप्राग्नेदिविष्टिषो आत्मा विप्राजुत्यवस्तुदसो माभिप्रजाः बृहद्भा बिभ्रतो हविरग्ने मत्ताय दासुटे रातर्याम्नस्सहस्रदसो ममेयाय सन्त्या इहाद्यते व्यञ्जनम् बरीरासादयामसो सर्वाञ्चन्दे व्यञ्जनमग्ने यक्षसोदिभिः अयम् सोमस्तुता नमस्तम्पादधिरोऽन्यम् येषो वृषा पूर्व्याद्योच्छरि प्रियादिवः सुरेवामश्विना बृहत् यादस्रा सिन्धो मातरा मनोदरारयीनाम् धिया देवामसुविदा पत्यम् देवाङ्गगुहासो जोर्नायामधिविष्टपि यद्भाम्रथो विभिष्पदात् भविषाधारो अपाम् पिबत्यपपूरिन्दरा पिता कुटस्य दर्शनिः आधारो वाम् मदीनाम् न सत्यामतवचसा पातम् सोमस्य दृष्टिया जानः पीपरदस्विना ज्योतिष्मतीतमस्तिनः तामस्मे रासासाविषम् मानो नामादीनाम् यातम् पारायगन्तवे युञ्जातामस्विनारसम् अरिक्रम् वाम् दिवस्पृतीर्थे सिन्धूनाम् रथाः धियायो यज्रयिन्दवः
दिवस्कन्वासयिन्दवो वसु सिन्धूनाम् पदे स्वम्भक्रिम् गुहादिच्छतः अभूद्भावो अंसवेरण्यम् प्रति सूर्याः व्याख्यजिह्वयासीदः अभूद्पारमेकवेपन्थारुतस्य साधिया अदर्शिविसृजद्दिवः तत्तदिदस्मिनो नवो जनिता प्रतिभूषति मदे सोमस्य विप्रातोः तामसाना विवस्वति सोमस्य भीत्या गिरा परष्वच्छम् भो आगतम् युवोरुषानुश्रियम् परित्मनोरुपाचारते कृतावानतो अक्तुभिः उभावीमनमस्मिनो भारः सर्मा यच्छतम् अभिद्रियाभिरोतिभिः अयम् वाम् मधुमत्तमः सुतः सोमारुता वृथा तमस्विना विवदम् धिरोऽह्नम् धत्तम् रत्नानि दाशुषे गन्धुरेण त्रिपदा सुपेत सारथेनायातमस्विना कण्वानो वाम् ब्रह्म कण्वम् यद्भरे तेषाम् सुदृढतम् भवम् अश्विना मधुमत्तमम् पादम् सोमामृता वृथा अथाद्यतस्रावसुविभ्रतारथे दास्वाम् समुपगच्छतम् ऋषधस्ते वरिषि विश्ववेदसामध्वा यज्ञम् विमिक्षतम् कण्वा सोमाम् सुसोमा अभिद्यावो युवाम् भावन्ते अश्विना याभिः कण्वामभिष्टिभिः प्रावदम् युवमश्विना तारिष्टास्माङ्कावतम् सुभस्पति पातम् सोमामृता वृथा सुदासेन स्रावसुविभ्रतारथे वृक्षो महतमस्विना यजम् समुद्रादुतवादिवस्पर्यस्मे धत्तम् पुरस्पृहम् यज्ञासत्यावरामसि यद्वास्तो अधिदुर्वसे अतो रथेन सुकृता नागतम् साकम् सूर्यस्य रश्मिभिः अर्वाण्याभाम् सप्तयोध्वरश्रियो वहन्तु सवनेतुप इषम् वृञ्जन्ता सुकृते सुदानभाभिर्यस्तीतम् नरा तेन सत्यागतम् रथेन सूर्यत्वजा तेन तस्मदोहथुर्दासुषेव सुमध्वस्वमस्य बीतये उक्तेभिरर्वागमसे पुरोवसो अर्कैश्च निष्पायामहे सस्वत्कन्वानाम् सदासि प्रियेहितम् सोमम् प्रवसोरश्विना सह वामेन नपुषोऽव्योच्छादिहितर्दिवः सहद्युम्नेन बृहदाविभावरिराजादे विरास्वाजी अश्वापते कोमदेर्विश्वसुविदो भूरिच्चवन्तमस्तवे उदीरय प्रदीपालोटदा पुनश्चोदराधो मघोना उवासोटावुच्चाचलयेरथाना ये अस्य आचरणेषु दद्रिरेत पुत्रेणश्च वस्यवाः पुषो ये ते प्रजामेषु युञ्जते मनो दानाय सूनयाः अत्र हरत्कण्वयेषाम् कण्वतमो नाम गृणाति गृणा आधायो देव सूनर्युषायादिप्रभुञ्जति जनयम् तीर्णम् पद्मदीयत उत्पादयति पक्षिणाः विजासृजति समानम्यार्तिनः पदङ्गभेद्योदति अजो नकृष्टे वक्तिवाम् दासते ज्योष्टो वाजिनीवति येषायुक्तवरामदः सूर्यस्योदयनादधि शतमन्द्रे विश्वगुणा इयम् वियात्यभिमानोषान् विश्वामस्यानामचक्षसे जगज्योतिष्कृणोति सूरैः अपद्वेषो मघोरीदिहितादिव उषावुच्छदमसृषाः उषाभायि भानुना चन्द्रेण दुहितर्दिवः आवहन्ते भो यस्मभ्यम् सौभानम् यच्छन्ते दिविष्कृयो विश्वस्य प्राणनम् जीवनन्ते वियजुच्छति सूरैः सा नोनतेन बृहदावी
भावरिसृतिचित्रमघेघमम् पुषोवाचम् विवम् स्वयश्चित्रमानुषे जने तेन सुकृतो अध्वरामुपयेत्वा गिरन्तिवह्नायः विश्वान् देवान् आवहतोमबीजयेन्दरिक्षादुषस्वाम् सास्मासु धागो मदस्वावरुचा अमुषोवाचम् सुवीर्यम् यस्यादृतन्तो अर्चयः प्रतिभद्रादृक्षत सा नो रजम् विश्ववारम् सुपेशसमुषा ददातु सुड्यम् ये सिद्धित्ता मृषयः पूर्वभूतये जुहोरेवासेमहि सा नस्तोमा कविग्रीणीराधसोषश्रुत्रेण सोऽधिषा उषाय दद्यभानुना विद्वारा वृणवो दिवः प्रणो यच्छदादमृगम् प्रसुच्छद्दिप्रदे विगोपाधीर्षाः सन्नो राजा बृहदा विश्ववेददामि विश्वासमिलाभिरा संयुम्नेन विश्वतुरोषो महि संवाजैर्वाजिनीवति उषो भद्रेभिरागयति कश्चिद्रो जनादधि पहम् कर्णप्त बकुपत्वा सोमिनो गृहम् सुपेदसम् सुखम् रथयमध्यस्थावुषस्ताम् तेनादुष्प्रवसन्दनम् प्राभाद्यदूरितद्दिवः वयश्चित्ते पदत्रिणो दिवश्च दुष्पदर्जुनि उषप्राणम् ऋतो वृणो दिवो अन्तेभ्यस्परि यच्छन्ते रत्नधर्मिष्टमाभासीरोचनम् ताम् पामूर्वसो यवो गीर्भिः कर्मा अभूषत उदत्यम् जातमेतसम् देवम् वहन्ति केतवाः दृशे विश्वाय सूर्यम् अपत्येतायवो यथा नक्षत्रायम् चक्षुभिः सूर्याय विश्वचक्षसे अदृष्टमस्य केतवो विरस्पयोजनाङ्गनो भ्राजन्तो अग्नयो यथा तरणिर्विश्वदर्शनोर्ज्योतिष्कृताधिसूर्य विश्वमाभासिनोचनम् प्रत्यम् देवानाम् विषप्रत्यङ्गुदेशिमानुषान् प्रत्यम् विश्वम् सदृशे येनावावकचक्षसाभुरण्यन्तम् जनाङ्गनो त्वम् वारुणपस्यासि विद्या मे निरजस्पृत्वाभिमानो अक्तुभिः पश्यन् जन्मानि सूर्य सप्तत्वा हरितो रथे वहन्ति देवसूर्य सोतिष्के संविचक्षण अयुक्तसप्तसन्ध्युवस्तूरोरसस्य नत्याः ताभिर्यादिष्वयुक्तिभिः उद्भयम् तमसत्परिज्योतिष्पस्यम् तमुत्तरम् देवम् देवत्रासो जगन् मज्ज्योतिरुत्तमम् उद्यन्नद्यमित्रमः आरोहणमुत्तरान्तिमम् रुद्रोगम् मम सूर्य हरिमानम् च नाशय सुकेषुवे हरिमानम् रोपणाकासु दध्वसि अथो हरिद्रवेषु मे हरिमानम् निदध्वसि उदराजयमादित्यो विश्वेन सहसाः विगन्धम् मह्यम् रन्धयन्मो अहम् वीक्षते रथम् अभिद्यम् भेदम् पूर्वभूतवृग्मिनमिन्द्रम् गेर्भिर्मददामस्मो अर्णवम् यस्य द्यावो न विचरन् दिमानूषा भुजेमम् निष्टमभिवक्तावच्चत अभीनामन्वन् स्वभिष्टिभूतयोऽन्तरिक्षक्रान्तरीभिरावृतम् इन्द्रम् रक्षा सर्वभो मदच्युतम् सचक्रातुम् जनानि सोमृतारोहते त्वम् गोत्रमङ्गीरोभ्यो नृढोरबोधात्र ये सददूरेषु गादिवित् स्वसेन जित्विमलायाः बहोवस्वाजामत्यम् वावसानस्य नर्तयन् त्वमवामविधाना वृणोरबाधारयः पर्वते दानो मद्वसु वृत्रम् गितिम् कृतमसावधीर इमादित्सूर्यम् दिव्यारोहयोधृते
त्वम् मायाभिरपमायिनो धमस्तुधाभिर्जे अभिसुप्तावजुह्वत त्वम् विप्रान् रमणः प्रारूढः पुनः प्रविजिष्वानन्दस्य वत्येष्वाविथ त्वम् दुःखम् दृष्टहत्येष्वाविधारम् भयोति निर्वाय संवारम् महान्तम् दिदर्भदन्यक्रामे पदासनादेवतस्य हत्यायुजिग्रिरे ते विश्वादवीषीषध्यघ्रितादपराधस्तोपवीथाय हर्षते तव वज्रश्चिकिते भाग्वोर्हितो वृश्चादत्रो नभविश्वानि वृष्ट्या प्रियानीष्यार्यान्ये जलस्य वो बलिहिष्मादे रन्धयासादप्रदाने साती भवयमानस्य जोदिता विश्वेत्तादे दधमादेषुजागन अनुप्रदाय रन्धयन्नवप्रदानाभूविरिन्द्रस्तथयन्ननाभुवः वृद्धस्य जिग्मद्धतोऽद्याविरक्षतस्तवानो मम्रो विजगानसन्दिगाः तक्षद्यत्त उशनासगा साधवो विरोदासी मत्मना बाधते सवाः आत्मावादश्च नमनो मनोजुज आपूर्यमानमहवन्नभिस्रवाः मन्दिष्टयदुसने काव्ये सखाम् इन्द्रो भङ्गुमङ्कुशराधीतिष्ठति उग्रो ययुनिरवस्रोदासादृशद्विकृष्णस्य द्रम्भिता ऐरयत्पुराः आस्मारथम् वृषमाणेषु तिष्ठजिगार्यादस्य प्रभृतायेषु मन्दसे इन्द्रयथा सुतसो मेषु जागनो धर्माणाम् स्वगमानो हसे दिवि अदलार्भाम् महते वाजस्य मे कक्षीवादे वृषयामिन्द्रजम्भरे मेना भव वृषणस्तस्य सुक्रतो विश्वेत्तादेशवानेन प्रवाच्या इन्द्रो अस्यायुषुभ्यो निवेगे भद्रेणस्तो मोदुर्यो नयूपाः अश्वयर्गव्योराधयुर्वासोजरिन्द्रयन्द्राय आख्यायति प्रयन्ता इदम् नमो ऋणभाय स्वराजे सत्यदुष्माय तपसे वाचि अस्मिन्निन्द्रवृजने सर्ववीरास्मत्सूरिभिस्तवसर्वम् स्याम यम् सुमेषम् माहया स्वर्विदम् सदम् यस्य शुभस्ताकमीराते अथत्यन्नवाजम् हवनस्य तम् प्रथमेन्द्रम् भवत्याववाचे सुभक्तिभिः सपर्वादो न धरुणेष्वच्यूतः सहस्रामोदिस्तवेषेषु वावृधे इन्द्रो यद्वृत्रमवाधीन्न देवृतमुग्रम् नन्नाम् सुजर्घृणानो अन्धसा स हेद्रोद्वरिषो भप्रबूधानि चन्द्रमुग्रो मदावृद्धो मनीषिभिः इन्द्रम् तमक्वे स्वभस्यया धियामम् तरिव प्रिरन्धतः आयम् वृणन्ति दिविदत्नावरेण समुद्रन्न शुभ्वा अश्वाभिष्टायः तम् रत्रहत्ये अनूदस्तु रोदयस्वष्मा इन्द्रममाता क्रोधप्सवः अभिस्तवृष्टिम् वदे अस्य युध्यतो रग्भीरीव प्रभणे सस्वरोदयाः इन्द्रो यद्भद्रीघृणानो अन्धसाभिनद्वरस्य वरिधीनिवत्रितः हरीघृणाय रतिजित्तिवेदभोपो वृत्तिरजासो बुद्धमासायते वृत्तस्य यत्नामणे दुर्गभिस्तनो निजगन्धहन्वोरिन्द्रयम् जगम् हृदन्नयित्वा निर्णम् योर्मयो ब्रह्माणेन्द्रतमया निवर्धना त्वट्टा चित्ते युज्यम् वामृधे तवस्तदक्षवज्रमभिभूत्योजसम् वै विस्तम्भदत्करमिन्द्रवृत्तम् मनोडेकादुजन्नवः अयच्छता वाक्पोर्वज्रमायतमधारजो दिव्यासूर्यम् दृशे बृहस्पश्चन्द्रमणामध्ययुक्षा अमगृह्णतभियसारोहणम् दिवः यन्मानोषप्रधना इन्द्रमोदयस्त्वन् वृषाजो मरुतो वादन्मनो योऽस्तीदस्यामहेश्वरादयो यमेद्भियसा भद्रा इन्द्रते प्रकृतस्य यत्पद्म
धानस्य रोदसीमते सुतस्य तपसाभिरच्छिराः यदि निर्विन्द्रपृथिवीतसभुजिराणि विस्मानगनम् दृष्टयाः अत्राह देवगमन्विष्णुतम् सहोद्यामनसमसाभिर्हना भुवते तमस्य बालेन च सोऽप्यो मनस्तु भूत्यो यावते धृतन्ननः सकृते भूमिम् प्रतिमानमोज सोमस्तः परिभूरेष्यादिवम् त्वम् भूमः प्रतिमानम् पृथिव्यारिष्टवीरस्य बृहदः पतिर्भूः विश्वमाप्राः अन्तरिक्षम् महित्वा सत्यमध्वानकीरण्यस्तावाने अयश्चर्या वा पृथिवी अयव्यचो न सिन्धवो रजसो अन्दमानसो नोदस्त्वमृष्टिम् वदे अस्य युध्यदयेको अन्यम् च कृते विश्वमारुषके आर्चन्नत्र मरुतस्तस्मिन्नादौ विश्वे देवासो अमरन्नृत्वा प्रकृतस्य यद्भृष्टिमता वधे गणित्वमिन्द्रप्रत्यानम् जगन्थ ओषवाचम् प्रमहे भारामहे गिर इन्द्राय सदाने विवस्वतः नो सिद्धिरत्नम् सततामिवावीदन्नदृष्टरद्राविनोदेषु तस्य दुरो अश्वस्य दुरयन्द्रघोरासि दुरोजवस्य वसूनयिनस्पतिः शिक्षाननः प्रतिभोगामकर्षणः सखाजगभ्यस्तमिदम् गृह्णीमसि सतीमयेन्द्रपरजमस्तमतवेदितमभिदश्चेति देवसु अतस्कङ्ग्रभ्याभिभूताभरमात्मा यतो जरिदुः कामामूनैः येभिर्द्युभिः सुमना येभिरिन्दोभिर्निरन्धानामालिन्दोभिरस्तिनाः इन्द्रेण दस्यम् दयम् दयिन्दोभिर्युदत्वेण दस्तमिटाराभेमहि समिन्द्रराजासमिटाराभेमहि संवादे पुरश्चन्द्रेण विद्युभिः संदेव्या प्रमत्या वीरसुष्मजागो अग्रजा स्वामत्यारभेमहि ते त्वामदा अमदन्तानि नृत्यादे सोमासो वृत्रहत्येषु सत्पदे यत्कारवेदस वृत्राण्यः प्रतिपरिषट्पादेनि सहस्राणि वर्षयाः युधायुधम्भेदेषु धृष्टया पुरापुरम् समिदम् हंस्योजसा नम् जाजिलिम् न सख्या परामतीनि वर्षयो नमोचिम् नाम माजिनम् कङ्करम् च मुखपर्णयम् वधीस्ते जिष्ठयाति दिग्पस्यावर्तनी त्वम् सदावगृहे तस्याभिरत्पुरो नानुदः परेषूतारिजिष्वना त्वमेकाञ्च नराज्ञोद्यद्दशा बन्धुना शुश्रवसोपजग्मुषाः षष्ट्यम् सहस्रानपतिम् नवश्रुतो निषट्रेण रत्याजुष्पदा वृणके त्वमावितशुश्रवसन्दभोदिभिस्तभद्रामभिरिन्द्रतोर्वाजानम् त्वमस्त्रैकुत्समधिदिग्ममायुम् महेराज्ञेयूने अरन्धनायः यमुद्रेन्द्रदेवगोपासखायस्ते शिवगमासामा वांसो रामत्वया सुवीराग्राधीयायुः प्रतरम् दधानाः मानो अस्मिन्मघमन् वृत्सुम् भाजिनहिते अन्तस्तमकल्परीनसे अक्रम् वयो नद्यो क्षोमीर्भिरासमारता अर्चा सक्राय साजिने सतीवते श्रीमन्तमिन्द्रम् महयन्न विष्टुहि यो धृष्णुनाशमसारोदसी उभे वृषा मृडत्ता वृषभोर्भ्युञ्जते अर्चादिमे बृहते सोष्या अम्बजस्तक्षत्रम् यस्य धृषतो दृढम् मनाः बृहत्स्रवासो नो बर्हणा गृहः पुरो हरिभ्याम् वृषभो रथो गिडः त्वम् दिवो बृहदः सानो गोभयो पद्मना धृषता संवरम्भिनरे यन्वाजिनो वृन्दिनो मन्दिना दृढः
रक्षिताम् नवस्तिमसनिम् पृथन्यसि नियदृणक्षिस्वसरस्य मूर्ध्वनिषष्टस्य चिद्वन्दिनो रोपत्मना प्राचीनेन मनसा बर्हणावधाय दत्यादिकृणवक्कस्वापरि त्वमावितनर्यम् दुर्वसंज्ञम् तम् दुर्वीतिम् वय्यम् सनकृतो त्वम् रथमेत सङ्कृत्येधने त्वम् पुराणभजिम् तम् भयो नव सघाराजासत्प्रदिस्तु सुभद्रो राजौर्यः प्रतियस्तादमिन्वति उक्ता वायोभिर्णाधिराजसादानूरस्मा उपरामिन्वते दिवः असमाम् क्षत्रमसमामनीषा प्रतो मवापदा सन्तु नेमे एत इन्द्रदजुषो वर्धयन् दिवहि क्षत्रम् स्तवीरम् वृष्टम् च तुभ्ये देवाहुलात्रे दुग्धास्तमोषधस्तमदा इन्द्रवाणाः यास्मे दर्पया काममेषामथामनो वसुदेयाय कृष्व अपामदिष्टद्धर्णः परन्तमोऽन्तर्वृत्रस्य जठरेषु पर्वतः अभीमिन्द्रो रत्यो भक्षिणा यदा विस्तानष्टा प्रावणेषु जिघ्नते सदेवेधमदीदाद्युम्नमस्मे महिक्षत्रम् जनाशालिम् रगम्यम् रक्षाजनामघोणः पायसूरेन्द्राये जनस्वभत्यायुषेदाः युवस्तीदस्य वरिमा विवप्रथयन् गृह्णबन्धा पृथिवी जनप्रति देवस्य पुष्पाञ्चर्षणिभ्यः आदवस्यति वज्रम् तेजसेन वंसकः सोऽर्णमवो नद्यः समुद्रयः प्रतिगृह्णाति विश्रिताभरीमभिः इन्द्रः सोमस्य पीतये मृगायते सनात्स युध्मवोजसापनस्यते तम् तमिन्द्रपर्वतन्न भोजसे महोरम्णस्य सन्मानाभिरज्यसि प्रवीर्येण देवताति चेकिते विस्तस्मा पुत्रः कर्मणे पुरोहितः स युत्मनेन मत्स्युभिर्वचस्य ते चारुजनेन प्रब्रुवाण इन्द्रियम् वृषा चन्दुर्भवति नर्यतो वृषा क्षेमेण धेनाम् मघवाजिलिम्बाति स यन्महानि सविधानि मध्मना कृणोति युध्मवोजसाजनेभ्यः अधाजनश्रद्धादधित्युषीमद इन्द्राय वज्रम् निघनिघ्नते पथम् सयिष्टाकस्य सुजानानि कृत्रिमाक्ष्मयामृधानवोजसा विनाशयन् ज्योतिम् विगण्डन्न मृगार्यज्यवेव शुक्लश्चत्तवा अपस्रेजते ज्ञानायमनस्तोमवामन्नस्तु चेर्वाञ्जाहरी वन्दनस्तुताविधि जमिष्टादस्तारातयो इन्द्रजेन त्वागेतादभ्रमन्ति भूर्णायः अप्रक्षितम् वसो विपर्णिहस्तायोर्षाधम् सहस्तन्विस्तृतो दधे आवेदासो पदासो न कर्तृभिस्तनूरुते प्रतापयन्द्रभूरायः एष प्रभूर्वीरवदस्य संवृणोद्योनयोषामुदायम् स्तभुर्मणीः दक्षम् महेमायजते हिरण्यजमृथामावृत्या हरियोगमृभ्वासम् तन्मूर्तयो नेभन्निषः परीलतस्तमुत्रन्न सञ्चरणेन निश्चवाः पतिम् दक्षस्य विदतस्य नूनो गिरिम् नभेनाधीरोहतेजसा सदुर्पणिर्महारेणुपुंसे गिरेर्दृष्टिर्न भ्राजते दुजासवाः येन दुष्टम् माजिनामायसो मुदे दुभ्र आभूषो रामयन्निदामानि देवी यदिदवीढेत्वा वेधोदयेन्द्रम् दृढत्युडदम् न सूर्याः यो धृष्टनासमसाबाधचेतमय्यत्तिरेणम् बृहदर्हरिष्मणीः प्रियत्तिरो धरुणमच्युतम् रजो दृष्टमो दिवादासु बर्हणा स्वर्मीडे जन्मदा इन्द्रहर्षाहन् नृत्यम् निरपामोऽब्जो अर्णवम् त्वम् दिवो धरुणम् दिशवोजसा पृथिव्या इन्द्रदशानेषु मागीनः
त्वम् सुतस्य मदे अर्या अपो विदर्तस्य समया पाश्चारुजः प्रमङ्गिष्टाय बृहदे बृहत्ताय सत्यदुष्टाय तपसे मतिम्भारे अपामेऽप्रभने यस्य दुर्धरम् राधो विश्वायुतवासे अपावृतम् अथ देविस्तमनोहासधिष्ठज आपो निम्ने वसमानाः विष्मातः यस्पर्वतेन समसीतः यत इन्द्रस्य वज्रस्प्रसीदाहिरण्यजाः अस्मै भीमाय नमसा समध्वरौषो न शुभ्राभरापनीयसे यस्य धावस्रवसेनामेन्द्रियम् ज्योतिरकारिहरितो नायासे इमेता इन्द्रदेवयम्बोरष्टदयेत्मारभ्यजरामसि प्रभोमतो नयेत्वधन्यो गिर्वणो गिरस्तरक्षोणीरीव प्रतीनो अर्घ्यतद्वचाः भूयेन इन्द्रवीर्या अन्तरस्पस्यश्च स्तोतुर्भगवन्ताममावृण अनुतेद्योर्गृहति वीर्यम् ममय्यम् च ते पृथिवीने भोजसे तमिन्द्रपर्वतम् महामुरम् वज्रेण वज्रम् पर्वतश्च कर्तित अपासृजो निवृतास्तवा अपःसत्रा विश्वम् दधिषेकेव हंसाः नोजिःसहोजा अमृतो निदुन्दते होतायद्धूतो अभवद्विवस्वतः विसादिष्टेभिः पतिभिरजो महादेवताता हविषा विवासति आस्त्वमत्ना शिवमानो अजरस्पृष्टनिष्कन्नादशेषु तिष्ठति अद्यो न पृष्ठम् प्रोषितस्य रोचते शिवो न सानुस्तनयम् न चित्रदते प्राणारुग्नेभिर्वसोभिः पुरोहीतो होतानिषत्त्वारयिषानमत्यः तथो न विक्षुयञ्जधानायुषुभ्यायुषत्वार्या देवरिण्वति विवादजूतो दशेषु तिष्ठते वृथा जुहोभिस्कृण्याति विष्मणीः ऋषुयदग्ने मलिनो मृषायुषे कृष्णम् दये मरुधूर्णे अजर तपुर्जम् भोमन आपात ज्योतितो ज्योतेन सापाम् अववादिवम् सागः अभिर्भजन्नक्षीरम् वाजसारदस्तादुस्तरथम् भजते पदत्रिणाः ददृष्टा मृगभो मानुषेष्वारयन्नकारम् सुभञ्जनेभ्यः होतारमध्ये अतिथिम् वरेण्यम् मित्रम् न सेवम् दिव्याय जन्माने होतारम् सप्तम् बाधतो वृणते अध्वरेषु अग्निम् विश्वेडामरतिम् वसूनाम् वर्जामिप्रयासायामि रत्नम् अच्छिद्रासो नो जगतो नो अध्यस्तोभ्यो विक्रमः सर्वा यच्छ अग्ने गृणन्तमुम् नाथपुरुषोर्जो नवात्मोऽध्यायासीभिः भवावरोधम् गृणते विभावो भवामघवन्मनवध्यः सर्वा वृष्ट्याग्ने अम्नासो गृणन्तम् प्रातर्मक्षो धियावासुज्जगम् ज्ञाते अजादिदग्ने अग्नयस्ते अन्येत्ते विश्वे अमृतामादयन्ते वैश्वानरनाभिरशिक्षितीनाम् स्थूले वजनाम् कुपमित्यायन्त मूर्धादिवो नाभिरग्निः पृथिव्या अथा भवदरतीरोदस्योः सन्ता देवासो जनयन्त देवम् वैश्वानरज्योतिर्यार्याय आसूर्येण रश्मयो ध्रुवासो वैश्वानरेयधिरेणावसूनि यामर्मदेष्वोषधीष्वत्सयामानुषेष्वशिरश्चराजा विषतीवसूनवेरोदसीतिरो होता मनुष्यो होनदक्षाः स्वर्पते सत्यलक्ष्माय पूर्वेर्वैश्वानराय मृतमाय जग्नीः दिवश्चित्ते बृहतो जातवेदो वैश्वानरः प्रवीरिजेमहित्वम् राजागृष्टीनामासि मानुषीणाम्
देवस्य कर्थ प्रणोवाहितम् रेणवस्य वोचम् यम् पौरवो वृत्रहणम् सृजन्ते वैश्वानरोदस्य भक्तिर्च घन्वा काष्ठावसम्भारम्भेत् वैश्वानरो वा यम्ना विश्वदृष्टिर्भरद्वाजेषु जगतो विभावा सातवनेजे सदने विरक्तिः पूर्णेजे जारते सूनृतावान् मन्यम् जलसम् विजलस्य केतुम् सुप्राप्यम् दूतम् सत्योऽर्थम् जगमानम् रजमेव प्रशस्तम् राजिम् भारद्भृगावेमादलिष्वा अस्य दासूरुपयासस्य जन्ते हरिष्मन्दभुषिजो ये समर्ताः दिवस्यत्पूर्वोऽन्यासा दिवोता वृक्षो विस्मृतिर्विक्षुभेदाः सन्दव्यासीहृत आजायमानमस्मत्सु केर्तिर्मधो जिह्वमस्याः यमृत्युजो मृजने मानोषा सप्रयस्पन्द आजभोजीजानन्त उषिक्पा भगोवसर्मानोरेषु वरेण्यो होताधाय विक्षु नमो राग्रहवादर्तमार्भोवत्र युपतीरजीना वयम् प्रतीमग्नेरजीनाम् प्रशंसामो भतिभिर्गोचमासः आसन्नमायम् फलम् वर्जयन्तः प्रातर्मक्षो धिया वा सुर्जनम् यात् अस्मायिदप्रतवसे दुराय प्रयोनहर्म्यस्तोमम् माहीनाय द्वितीषमायाद्वेगमवोहमिन्द्राय ब्रह्माणि राततमा अस्मायुधप्रजयिभप्रयम् शिभराम्याम् घोषम् बाधे सुवृत्ति इन्द्राय हृतामनसा मनीषा प्रत्नाय पत्ये धियो मर्जयन्त अस्मायुधत्यमुपमम् स्वर्षाम् भराम्याम् घोषमास्येन ब्रह्मिष्ठमच्छोक्तिधर्मदीनाम् सुवृत्तिभिः सूर्यम् वा वृषद्भिः अस्मायुधस्तोमम् संहीनो विरसन्नतष्टे वतत्सीनाय गिरश्च गिर्वाहसे सुवृत्तीन्द्राय विश्वमिन्वम् मेधीराय अस्मायुधशक्तिविवस्रभस्येन्द्रायार्कम् जिह्वा आसमञ्जे वीरम् दानौकसम्बन्धध्ये पुराङ्गोक्तश्रवसम् धर्माणम् अस्मायुधत्वष्टा दक्षद्भद्रम् स्ववस्तमम् सूर्या अम्रणाय वृत्रस्य चिद्विदद्येन वर्णातु जन्नीशानस्तु जताकीयेधाः अस्येतु मातुः समानेषु सद्यो महः पितुम् पापिपाञ्चार्वन्नाः मुषायद्विष्णुः पचतम् सहीयान्विध्यद्वराहम् तिरो अद्रिमस्ता अस्मायुधघ्नाश्चिद्देवपत्नीरिन्द्रायार्कमहिहत्य वूः परिद्या वा पृथिवी च भ्रमुर्वीलास्य ते माहिमानम् परिष्ठः अस्येदेव प्रवीलिते महित्वम् दिवस्पृथिव्याः पर्यन्तरिक्षात् स्वरालिङ्ग्रोदमा विश्वगोत्रस्वनिरमत्वोपक्षेरणाय अस्येदेव सवसा सुषन्तम् मृगश्चद्वज्रेण वृत्रमिन्द्राः गानाम् प्राणा अवनीरमुञ्चदभिस्रवो धावने सचेताः अस्येतत्वेषकानन्दसिन्धवः परियद्वज्रेण सीमयच्छत् ईशानगद्गासुषेण सस्यम् दुर्वीतये गाधम् दुर्वनिष्टः अस्मायुधप्रभरातु जानो वृत्राय वज्रमीशानक्तियेधाः गोर्णपर्वविराजातिरस्तेष्यन्नन्नाम् श्रवाम् चलद्भिः अस्येदुप्रब्रूहि पूर्याणि तुलस्य कर्माणि नव्यामुक्थैः युधे यजिष्णान आयुधायमानो निरिणादिशत्रून् अस्येतुभिया गिरयश्च दृढाद्या वा च भूमा जरुण
विप्रस्तु चेते उपो वेदस्य जोगुवानभोनिम् सद्यो भूवद्वीर्याय नोधाः अस्मायुधुत्यतमुदाय्येषामे गोजद्भव्ने भूरेरीशानः ऐलसंसूर्ये वस्पृधानम् सुवस्येषु श्रीमावदिन्द्राः देवादेहादियोजनासु वृत्तीन्द्रब्रह्माणि गोतमासो अक्रन् ऐषो विश्ववेशसन्धियम् धा प्रातर्मक्षूध्यावसुजगम्यात् प्रमन्महेशवसानाय सूषमाङ्गोषङ्गिर्वनसे अङ्गिरस्वते सुवृत्तिस्तुवदरिग्मयायाच्चामार्कम् नरे विश्रुताय प्रभो महे महि नमो भरध्वमाङ्गोष्यम् सवसानाय साम येनानः पूर्वे पितरः पदज्ञार्थम् तो अङ्गिरसोगा अविन्दन् इन्द्रस्याङ्गिरसाम् चेष्टौ विदत्सरमातनायाय धासिम् बृहस्पतिर्भिनदद्रिम् विदग्गाः समुस्त्रियाभिर्वावसन्तनराः सषष्टुभासस्तु भासप्तविप्रैः स्वरेणाद्रिम् स्वर्यो कोणमग्वैः शरण्यभिः फलिगमिन्द्रचक्रफलम् रवेण दरजोदशग्वैः गृणानो अङ्गीरोभिर्दस्त्वमिव रुषसा सूर्येण गोभिरन्धाः विभूम्या अप्रथयेन्द्रसानो जिवोरजमुपनमस्तभायः तदुप्रयक्षतममस्य कर्म दस्मस्य चारूतममस्तिदंसाः उपक्वरे यदुपरापिन्मन्मध्वन्नसो नद्या अस्कदस्रः विदायोरे धनजासनीले अयास्यस्तवमानेभिरट्टैः भगो रमेणे परमेभ्यो मन्नधारयद्रोदसी सुदंसाः सनाद्दिवम् परिभूमा विरूपे पुनर्भुवा युवती स्वेभिरेवैः कृष्णेभिरक्तोषारुषद्भिर्वपुर्भिराचरतो अन्यान्या सने विसख्यम् स्वपश्यमानः सूनुर्दाधारसवसा सुदंसाः आमासु चित्तधिषे भक्वमन्तः पयः कृष्णासुरशद्रोहीणीषु सनात्सनीला अवनीयभागाग्रलरक्षन्ते अमृताः सहोभिः गुरु सहस्राजन यो न पत्नीर्ध्रुवस्यम् दिष्पसारो अक्रायानम् सनायुभो नमसानव्यो अर्कैर्वसूयवो मतयो दस्पदद्रुः पतिर्न पत्नीरुषतीरुषन्तम् स्पृशन्ति त्वादवतावन्मनीषाः सना देवतपरा योगभस्तौ रक्षीयन्ते नोपदस्यन्ति तस्म जीवासिक्रतुमा इन्द्रधीरशिक्षा सजीवस्तमनस्सजीभिः सदायते गोतमयेन्द्रनव्यमदक्षद्ब्रह्म हरियोजनाय सुनीताय नश्यवतारणोधाः प्रातर्मक्षूधियावसृज्यहुन्यात् त्वम् महान्द्रयो हसुष्मैर्द्यावायज्ञानः पृथिवी अमेधाः यद्धते विश्वा गिरयस्तिरभ्वाभिया दृढासः किरणानैजन् आयद्धरीन्द्रविव्रता वेराते वज्रम् जलिता वाप्पोऽर्थात् येनाविहर्यतक्रतो अमित्रान् पुरयष्णादि पुरुहूतपूर्वीः त्वम् सत्य इन्द्रधृष्णुरेतान् तुमृभुक्षाणर्यस्त्वम् षाट् त्वम् कृष्णम् मृजने वृक्ष आनौ यूने कुत्सायद्युमते सुजाहन् त्वम् हत्यलिन्द्रज्योतिः सखा वृत्रम् यद्वज्रम् मृडकर्मन्नुघ्नाः
यद्धा दूरवर्णवनः पराचैर्विदस्योऽन्यो नावकृतो वृथाषाट् त्वम् हत्यदिङ्गारीषण्यम् दृढस्य जन्मर्ता नामजुष्टौ या अस्मदाकाष्ठा अर्वदेव धनेव वज्रम् स्मदित्यमित्रान् त्वाम् हत्यदिङ्गार्न साधौ स्वर्मेलेन न आजाहवन्ते तमस्वधा वय्यमासामर्यभूतिर्वाजेष्वदसाय्याभूत् त्वम् हत्यदिन्द्रसप्तयोध्यान्पुरो वज्रन्पुरुकुत्सायलब्धः गरीर्नयत्सुधा देवृथावर्गम् होरा जन्मरीवः पूरवेगः त्वम् ज्ञान्न इन्द्रदेव चित्रामिषमापो न पीपयः परिज्मन् ययासूरप्रत्यस्मभ्यम् जंसेत्मनमोऽर्धम् न विश्वधक्षरध्यै अकारितैन्द्रगोदामेभिर्ब्रह्माण्योक्ता हरिभ्याम् सुतेजसम्वाजमाभरानः प्रातर्मक्षू धियावसुज्जगुञ्जात् पृष्णे शब्दाय सुमघाय वेधसेनोधस्तु भृक्तिम् प्रभरामरुद्भ्याः अपो न धीरो मनसा सुहस्त्यो गिरः समञ्जे विदथेष्वाभुवाः ते यज्ञिरे दिवरिष्वासा भुक्षणो रुद्रस्य मर्या असूरा अरेपसाः आवकाशस्तु च यः सूर्या इव सत्त्वा नो न द्रत्सिनो घोरवर्पसः युवानो रुद्रा अजरा अभोघ्नो अवक्षुरद्रीगावः पर्वता इव गृहादिद्विश्वा भुवनानि पार्थिवा प्रत्यावयन्ते द्विजानि मज्मना चित्रैरञ्जभिर्वपूर्षे व्यञ्जते वक्षस्वरुक्माधीये दिवे शुभे अंसेष्वेषाम् निमेभिक्षुररिष्टयः साकम् जज्ञिरे सुध्वया दिवो नराः ईशानकृतोऽधुना योदिसादसोपातान् विद्युतस्तवीषीभिरक्रत दुहञ्जोधर्दिव्यानि धूतयो भूमिम् पिन्वन्ति मयसा परिद्रयः पिन्वन्त्यपो मरुतः सुदानवः पयो घृतवद्विदथेष्वाभुवाः अत्यन्नमिहे विनयन्ति वाजिनमुत्सम् दुहन्ति स्तनयन्तमक्षीतम् महिषासो माजिनश्चित्रभानवो गिरजो नस्वतवसो न घुष्यताः मृगायैव हस्तिनः खादधावनायदारूणीषु तवीषीरजिह्वम् सिंहायैव नानदधि प्रचेदसः पिशायैव सुपिशो विश्ववेदसः क्षभोजिन्वन्तः पृषादेभिर्नष्टिभिः समेत्सवाधश्च वदायि मन्यवः रोदसी आवदता गणश्रियो नृषादसूरास्तवदाहि मन्यवः आबन्धुरेष्वभजन्नदर्शदा विद्युन्नतस्थौ मरुतो रथेषु वः विश्ववेदसो ऋजिभिः समोऽगधः संविश्वासस्तवीषीभिर्विरप्सिनाः हस्तारयिषम् दधिरेकभस्योरणन्तसष्ट्वा वृषाखादयो नराः हिरण्ययेभिः पविभिः पयो वृथमुज्जिघ्नन्तापथ्यो ओनपर्वतान् मघायासस्वसृतो ध्रुवच्युतो दध्रकृतो मरुतोऽभ्राजदृष्टयः घृतम् पावकम् वनिनम् विचर्षणिम् रुद्रस्य सोनुम् भवसा गृणीमसि रजस्तुरम् तमसम् मारूरम् गणमृजेषिणम् मृगाणम् सत्तमसृजे प्रणो समर्थस्तमसादनाम् अतीतस्थौ वा भूतिमारुतो यमावद अर्वद्भिर्वाजम् भरते धनानृहीरारक्षम् क्रतुमाक्षेति पुष्यति सर्कृत्यम् मरुदः प्रत्सुदुष्टरम् द्युमन्तम् सुष्मम् मघवत्सु धत्तर धनस्मृतमुख्यम् विश्वदर्शनिम् तोकम् पुष्ये वतनायम् सतम् धिमाः नो
स्थिरम् मारुतो वीरवन्तमृतीषाहम् रयिमस्मासु धत्त सहस्रिणम् सजिनम् सुशुभांसम् प्रातर्मक्षू धियावसुज्जगम्याय